भगवते वासुदेवाय। अथ नवमोऽध्यायः। नारद उवाच। एवं सुरादयः सर्वे ब्रह्मरुद्रपुरःसराः नोपैतुमशकन्मन्यो संरम्भं सुदुरासदम्। साक्षात् श्रीः प्रेषितदेवैः दृष्ट्वा तन्महदद्भुतम्। अदृष्ट्वा श्रुतपूर्वत्वात् सा नोपेयाय शङ्किता। प्रह्लादं प्रेषयामास ब्रह्मावस्थितमन्तिके। तातः प्रसमयोपेहि स्वपित्रे कुपितं प्रभुम्। तथेति शनकैराजन् महाभाग्यवतोर्भकः उपेत्य भुवि कायेन ननाम विधृताञ्जलिः। स्वपादमूले पतितं तमर्भकं विलोक्य देवः कृपया परिप्लुतः। उत्थाप्य तच्छीर्ष्य दधात् कराम्बुजम्। काला हि वित्रस्तधियां कृताभयम् सतत्करस्पर्शधुताखिलाशुभः। सपद्यभिव्यक्तपरात्मदर्शिनः तत्पादपद्मं हृदि निर्व्रतो दधौ। यस्य तनुः क्लिन्नहृदयश्रुलोचनः अस्तौ सिद्धरिमेकाग्र मनसा सुसमाहितः। प्रेम गद्गदया वाचा तन्यस्त हृदयेक्षणः। प्रह्लादोवाच। ब्रह्मादयः सुरगणा मुनयोऽथ सिद्धाः सत्त्वैकतान्मतयो वचसां प्रवाहैः। नारादितुं पुरुगुणैरधुनापि पिप्रुः किं तोष्टुमर्हति समे हरिरुग्रजातेः। मन्ये धनाभिजनरूपितपः श्रुतौजस् तेजः प्रभाव बलपौरुषबुद्धियोगाः। नाराधनाय हि भवन्ति परस्ते पुंसो भक्त्या तुतोऽसि भगवान् गजयोत्थपाय। विप्रातु षड्गुणयुतादरविन्दनाभ पादारविन्द विमुखाच्छ्वपचं वरिष्ठम्। मन्ये तदर्पितमनोवचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः। नैवात्मनः प्रभुरयं निजलाभपूर्णो मानं जनाद् विदुषः कर्णो वृणीते। यदि यज्जनो भगवते विदधीतु मानं तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः। तस्मादहं विगत विक्लव ईश्वरस्य सर्वात्मना महि गणामि यथा मनीषम्। नीचो जया गुणविसर्गमनुप्रविष्टः पूयेत येन हि पुमान् अनुवर्णितेन। सर्वे ह्यमे विधिकरास्तव सत्त्वधाम्नो ब्रह्मादयो वयमिवेश न चोद्विजन्तः। क्षेमाय भूतय उतात्मसुखाय चास्य विक्रीडितं भगवतो रुचिरावतारैः। तद्यच्च मन्युमसुरश्च हतस्त्वयाद्य मोदेत साधुरपि वृश्चिक सर्पहत्याम्। लोकाश्च निर्वृतिमिताः प्रतीयन्ति सर्वे रूपं नृसिंह बिभयाय जनाः स्मरन्ति। नाहं बिभिं यजिततेति भयानकास्य जिह्वार्कनेत्रभ्रुकुटीरभसोऽङ्गदंष्ट्रा। आन्तस्रजः क्षतजकेशरशङ्कुकर्णान् निर्हादो भीतदिगिभादरिभिन्नखाग्रात्। त्रस्तोऽस्म्यहं कृपणवत्सलदुःसहोग्र संसारचक्रकदनाद्ग्रसितां प्रणीतः। बद्धा स्वकर्मभिरुसत्तमतेऽङ्घ्रिमूलम् प्रीतोपवरद शरणं हव्यसे कदा नो। यस्मात् प्रिया प्रियवियोग सयोग जन्म शोकाग्निना सकलयोनिषु दह्यमानः। दुःखौषधं तदपि दुःखमतद्धियाहं भूमन् भ्रमाभिवद मे तव दास्ययोगम्। सोऽहं प्रियस्य सुहृदः परदेवताया लीलाकथास्तव नृसिंह विरिञ्च गीताः। अञ्जस्ति तर्म्यनुगृणन् गुणविप्रमुक्तो दुर्गाणि ते पदयुगालय हंससङ्गः। बालस्य नेह शरणं पितरौ नृसिंह नार्तस्य चागदमुदन्वति मज्जतो नौः। तप्तस्य तत्प्रतिविधिर्य इहाञ्जसेष्टस्तावद्विभूतनुभृतां त्वदुपेक्षितानाम्। यस्मिन्यतो यर्हि येन च यस्य यस्मात् यस्मै यथा यदुतियस्त्वपरः परो वा। भावः करोति विकरोति पृथक् स्वभावः सञ्चोदितस्तदखिलं भवतः स्वरूपम्। मायामनः सृजति कर्ममयं बलीयः कालेन चोदितगुणानुमतेन पुंसः। छन्दोमयं यद् जयार्पितसोडसारं
संसारचक्रमजकोतिरेत त्वदन्यः स्वतं हि नित्यविजितात्मगुणः स्वधाम्ना कालो वशीकृतविसृज्य विसर्गशक्तिः चक्रे विसृष्टमजयेश्वरसोडिसारे निष्पीड्यमानमुपकर्ष विभो प्रपन्नम् द्रष्टा मया दिवि विभोऽखिलदृष्ट्यपाना मायुः श्रियो विभवेच्छति याञ्जनोऽयम् ये स्मत्पितुः कुपितहासविजम्बितभ्रो विस्फूर्जितेन लुलिताः सतुते निरस्तः तस्मादमुस्तनुभृता महिमासि सोऽज्ञा आयुः श्रियं विभवमैन्द्रियमाविरिञ्चात् नेच्छामि ते विलुलितानुर्विक्रमेण कालात्मनोपनय मां निजभृत्यपार्श्वम् कुत्रासि सह श्रुतिसखा मृगतृष्णिरूपाः पुयदं कलेवरमशेषिरुजां विरोहः निर्विद्यते न तु जनो यदपीति विद्वान् कामानलं मधुलभैः समयन्तुरापैः क्वाहं रजः प्रभव ईशतमोऽधिकेऽस्मिन् जातः सुरेतरकुले कुतवानुकम्पा न ब्रह्मणो न तु भवस्य न वै रमाया यन्मेर्पितः शिरसि पद्मकरः प्रसादः नैषा परावरमतिर्भवतो ननु स्यात् जन्तोर्यथात्मसुहृदो जगतस्तथापि संसेवया सुरतरोरिवते प्रसादः सेवानुरूपमुदयो न परावरत्वम् एवं जनं निपतितं प्रभवाहि कूपे कामाभिकाममनुयः प्रपतन् प्रसङ्गात् कृत्वात्मसात् सुरर्षिणा भगवन् गृहीतः सोऽहं कथं न विसृजे तव भृत्यसेवाम् मत्प्राणिरक्षणमनन्ति पितुर्वधश्च मन्ये स्वभृत्यर्षिवाक्यमृतं विधातुं खड्गं प्रगृह्य यद्वोचिदसद्विदित्सुस् त्वामीश्वरो मदपरोवतुकं हरामि एकस्त्वमेव जगदेतदमुस्य यत्त्वा माद्यन्तयोः पृथग्वस्यसि मध्यतश्च षष्ट्वा गुणप्यतिकरं निजमाययेदं नानेव तैरवसितस्तदनुप्रविष्टः त्वं वा इदं सदसदीश भवांस्ततोऽन्यो माया यदात्मपरबुद्धिरियं ह्यपार्थ यदि यस्य जन्म निधनं स्थितिरीक्षणं च तद्वै तदेव वसुकाले वदिष्टितर्वोः न्यस्येदमात्मनि जगद्विलयाम्बुमध्ये शेषेत्मना निजसुखानुभवो निरीहः योगेन मेलित्रगात्मनिपीतनिद्रस्तुर्ये स्थितो न तु तमो न गुणाश्च युङ्क्षे तस्यैव ते वपुरुतं निजकालशक्त्या सञ्चोदितप्रकृतिधर्मण आत्मगूढम् अम्भस्यनन्तशयनाद्विरमत्समाधेर्नाभीरभूतस्वकणिकावटवन्महाब्जम् तत्सम्भवा कविरतोऽन्यदपश्यमानस् त्वां बीजमात्मनि ततं स्वबहिर्विचिन्त्य नाविन्ददप्तशतमप्सु निमज्ज्यमानो जातेऽङ्कुरे कथमुहोऽपि लभेत बीजम् स त्वात्मयोनिरतिविस्मित आस्थितोऽब्जम् कालेन तीव्रतपिसा परिशुद्धभावः त्वामात्मनीश भुवि गन्धमिवाति सूक्ष्मम् भूतेन्द्रियाशयं ये विततं ददर्श एवं सहस्रवदनाग्रशिरः करोरु नासास्य कर्णनयनाभरणायुधाढ्यं मायामयं सदुपलक्षत सन्निवेशं दृष्ट्वा महापुरुषमापि मुदं विरिञ्चः तस्मै भवान् हयशिरस्तनुवं च बिभ्रत् वेदद्रुहावति बलौ मधुकैटभाख्यौ हत्वा नयच्छ्रुतिगणास्तु रजस्तमश्च सत्वं तप्रियतमां तनुमामनन्ति इत्थं रतिर्यग्रसि देवझसावतारे लोकान् विभावयसि हंस जगत्प्रतीपान् धर्मं महापुरुषपाशयुगानुवृत्तं छन्नः कलौ यद्भवस्त्रियुगोऽथ सत्वम् नैतन्मनस्तव कथासु विकुण्ठनाथ सम्प्रीयते दुरितदुष्टमसाधु तीव्रम् कामातुरं हर्षशोकभयैषणार्तं तस्मिन् कथं तव गतिं विमृशामि दीनः जिह्वैकतोच्युत विकर्षति मा वितृप्ता शिश्नोऽन्यतस्त्वगुदरं श्रवणं कुतश्चित् घ्राणोऽन्यतश्च फलद्रक्वच कर्मशक्तिर्वह्व्यः सपत्न इव गेहपतिं लुनन्ति एवं स्वकर्म पतितं भव वैतरण्या मन्योऽन्यजन्ममरणासन भीतं पश्यञ्जनं स्वपरविग्रहवैरमैत्रम् हन्तेति पारचर्पि प्रहिमूढमद्य कोन्वत्रितेऽखिल गुरो भगवन् प्रयास उत्तारणेस्य भव सम्भव लोपे हेतोः मूढेषु वै महदनुग्रह आर्तिबन्धो किं तेन ते प्रियजनाननुसेवितां नः नैवोद्वजे परदुरत्यय वैतरण्यास्त्वद्वीर्यगायन महामृतमग्नचित्तः सोचेततो विमुखचेतस इन्द्रियार्थ
मायासुखाय भरमुद्वहतो विमूढान् प्रायेण देवमुनयः स्वविमुक्तिकामा मौनं चरन्ति विजनेन परार्थिनिष्ठाः नैतान् विहाय कृपणान् विमुमुक्ष एको नान्यं तदस्य शरणं रमतोऽनुपस्ये यन्मैथुनादिग्रहमेधि सुखं हि तुच्छं कण्डूयनेन करयोरिव दुःखं तृप्यन्ति नेहि कृपणा बहुदुःखभाजः कण्डूतिवन्मनसजं विसहेत धीरः मौनव्रतश्रुततपोऽध्यययन् स्वधर्म व्याख्यारहो जप समाधय आपवर्ग्याः प्रायः परं पुरुषते त्वजितेन्द्रियाणां वार्ता भवन्त्युत न वात्र तुदाम्बिकानां रूपे इमे सदसति तव वेद सृष्टे बीजाङ्कुराविव न चान्यदरूपकस्य युक्ताः समक्षमवियत्र विचिन्वते त्वां योगेन वह्निम विदारुसुनान्यतः स्यात् त्वं वायुरग्निरवनिर्वियदम्बुमात्राः प्राणेन्द्रियाणि हृदयं च दनुग्रहश्च सर्वं त्वमेव सगुणो विगुणश्च भूमन् नान्यत्वदस्त्यपि मनोवचसा निरुक्तं नैते गुणानुगुणिनो महदादयो ये सर्वे मनः प्रवृतयः सह देवमर्त्याः आद्यन्तवन्त उरुगाय विदन्ति हित्वा मेवं विमर्श्य सुधियो विरमन्ति शब्दात् तत्तेरहत्तं नमः स्तुति कर्म पूजाः कर्मस्मृतिश्चरणयोः श्रवणं कथायां संसेवया त्वयि विनेति सडङ्गया किं भक्तिं जनः परमहंसगतौ लभेत नारदुवाच एतावद्वर्णितगुणो भक्त्या भक्तेन निर्गुणः प्रह्लादं प्रणतं प्रीतो यत्मन्यो रभासत श्रीभगवानुवाच प्रह्लाद भद्रभद्रं ते प्रीतोऽहं ते सुरोत्तम वरं वृणीष्वाभिमतं कामपूरोऽस्म्यहं नृणां माम प्रीणत आयुष्मन् दर्शनं दुर्लभं हि मे दृष्ट्वा मां न पुनर्जन्तु प्रात्मानं तप्तुमर्हति प्रीणन्ति यथ मां धीराः सर्वभावेन साधवः श्रेयस्काममहाभागाः सर्वासामस्य साम्प्रतिम् एवं प्रलोभ्यमानोऽपि वरैर्लोके प्रलोभनैः एकान्तित्वात् भगवति नैच्छत्ता न स्वरोत्तमः। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादचरिते भगवत्स्तवो नाम नवमोऽध्यायः। श्रीकृष्णार्पणमस्तु।